श्रीगुरुभ्यो नमः। न चेदं ब्रह्मात्मैकत्वविज्ञानं सम्पद्रूपम् इत्यारभ्य पठनीयम्। अत्र इदम् आशङ्क्यते ब्रह्मात्मैकत्वं वेदान्तवाक्येषु उपदिश्यते, परन्तु उपासनार्थम् उपदिश्यते इति यत् पृष्टं तस्य खण्डनमेव। उपासनाविशेषान् आदाय एकैकमपि रूपम् अत्र न सम्भवति इति। सम्पदुपासनमिति एकम् उपासनम्, अध्यासोपासनमिति अपरम् उपासनम्, उपासनस्य अवान्तरविशेषाः आगतं, बहुत्र आगतम्। एवं अपकृष्टे वस्तुनि उत्कृष्टवस्तुनः तादात्म्यचिन्तनम्। एवं अग्निहोत्रे अश्वमेधदृष्टिः क्रियते इत्युक्ते अग्निहोत्रहोमः अनुष्ठीयमानः अयम् अश्वमेधमेव करोमि इति तत्र तादात्म्य आरोपं कृत्वा चिन्तनं विधीयते, तेन फलविशेषो भवति इति। एतादृशम् उपासनं सम्पदुपासनम् इति उच्यते। अल्पालम्बनतिरस्कारपूर्वकम् उत्कृष्टवस्तुतादात्म्यदृष्टिः क्रियते। अल्पालम्बनम्, आलम्बनं नाम उपासनायां यत् उपास्यत्वेन एवं प्रतीकत्वेन स्वीक्रियते, तत् अल्पालम्बनं। तत्र अधिकवस्तुतादात्म्यचिन्तनं क्रियते, तर्हि तत् सम्पदुपासनम् इति उच्यते। यथा अनन्तं वै मनः, अनन्ता विश्वे देवाः, अनन्तमेव सः तेन लोकं जयति इति। इदम् उदाहरणं सम्पदुपासनस्य। किं क्रियते अत्र? मनसि विश्वे देवदृष्टिः क्रियते। मनः इति यदस्ति, मनः इत्युक्ते विश्वे देवाः एव इति। विश्वे देवाः तादात्म्येन मनसि चिन्त्यन्ते, भ्रमो न, बुद्धिपूर्वकम् एवं चिन्तनं क्रियते इति। कथम् इत्युक्ते अनन्तं वै मनः, मनः अनन्तं वर्तते इत्युक्ते प्रतिशरीरं मनः भिन्नम् इति कृत्वा अनन्तम् इत्यर्थो न। अनन्ताः वृत्तयः सन्ति। यदा स्वकीये मनसि चिन्तनं कर्तव्यं। स्वकीयस्य मनसः कथम् अनन्तत्वम् इत्युक्ते वृत्तिबाहुल्यात् अनन्तत्वमस्ति। विश्वे देवाः अपि अनन्ताः वर्तन्ते, तस्मात् किञ्चित् सादृश्यं लब्धम्। एवञ्च किञ्चित् सादृश्यं पुरस्कृत्य मनो नाम विश्वे देवाः एव इति एवं उपासनम् एकम् अनुष्ठीयते। एतदुपासनकाले कः विशेषः इत्युक्ते क्रमेण मनः इति मनस्त्वेन रूपेण मनः न प्रतीयते एव। उपासनकाले मनस्त्वेन रूपेण मनसः प्रतीतिमेव विहाय, अतएव अल्पालम्बनतिरस्कारेण, तिरस्कारो नाम मनः नैव प्रतीयते, विश्वे देवा एव प्रतीयन्ते। तथा न भवति, तस्मिन् काले न भवति। ध्यानकाले अहम् इति वृत्तिः मध्ये नष्टा भवति इति उच्यते। अपकृष्टे उत्कृष्टत्वप्रकारकमिति मास्तु, उत्कृष्टप्रकारकतादात्म्यचिन्तनम्। उत्कृष्टं किञ्चित् तादात्म्येन आरोप्यते। उत्कृष्टपदार्थे तस्य धर्मः प्रकारो भवति। इदानीम् अनन्तत्वं मनसः अपि अस्ति, विश्वेषु देवेषु अपि अस्ति। तत् अत्र चिन्त्यते, विश्वे देव तादात्म्यं मनसि चिन्त्यते। इदं किञ्चित् इतोपि विवेचनीयमस्ति, अग्रिमं पठित्वा वदामि। न च अध्यासरूपम् इत्यस्ति। अध्यासरूपं नाम अध्यासः इति अतस्मिंस्तद्बुद्धिः, सः अध्यासो न, भ्रमः इत्यर्थो न। अत्रापि बुद्धिपूर्वक आरोपः इत्येव, बुद्धिपूर्वकम् आरोपः क्रियते। शुक्तौ रजताध्यासः अबुद्धिपूर्वक आरोपः, इदं तु शास्त्रानुसारेण बुद्धिपूर्वकम् आरोपः क्रियते। एवं आहार्यज्ञानम्, आहार्य आरोपः अध्यासः। न च अध्यासरूपं यथा मनो ब्रह्मेत्युपासीत आदित्यो ब्रह्मेत्यादेशः इति च मन आदिषु ब्रह्मदृष्ट्यध्यासः। मन आदिषु पदार्थेषु
ब्रह्मदृष्टिः ब्रह्मत्वेन बुद्धिः ब्रह्मत्वेन चिन्तनं क्रियते मनसि आदित्यो ब्रह्मेत्यादेशः आदित्ये ब्रह्मत्वेन चिन्तनं क्रियते इति मन आदित्यादिषु ब्रह्मदृष्ट्यध्यासः इदम् अध्यासोपासनम् अथवा प्रतीकोपासनम् इत्यपि उच्यते अयम् अपरः प्रकारः जातं वा तत् प्रष्टव्यं खलु तदेव किं वैलक्षण्यमिति प्रष्टव्यं खलु अतएव मया जातं वा इति पृष्टं तदेव मया भवता उक्तं मया नावगतमिति मया द्वयोः को विशेषः उभयत्रापि अन्यस्मिन् अन्यदृष्टिः आरोप्यते तत् प्रायेण अपकृष्टे उत्कृष्टदृष्टिरेव आरोप्यते तुल्यं किल तत्र मनः विश्वे देवाः इति चिन्तनं क्रियते मनः ब्रह्म इति चिन्तनं क्रियते उभयत्र तुल्यं किल इत्युक्ते एतावान् अंशे एतावत्यंशे विशेषः तत् अत्र न लिखितं भाष्यकारैः न लिखितं तत्र एकमेव उपासनं प्रतीकोपासनम् इति भवति सम्पदुपासनम् इत्यपि भवति तत्र वैदिक उपासनेषु वैलक्षण्यं तत्र श्रुतिमुखेन अवगन्तव्यम् इदानीं सामान्य उदाहरणं वदामि प्रतिमायां विष्णुदृष्टिः क्रियते शङ्खचक्रगदा पद्मादि एवं प्रतिमां दृष्ट्वा विष्णुदृष्टिः क्रियते अत्र इदम् अध्यासोपासनं वा मया प्रतीकोपासनमिति शब्दः प्रयुज्यते इतः परम् अध्यासोपासनमिति पदं तथा न प्रसिद्धम् एवं शास्त्रग्रन्थे एव दृश्यते प्रतीकोपासनमिति प्रसिद्धतरं पदम् अध्यासोपासनम् इत्यस्यैव पर्यायपदं प्रतीकोपासनमिति प्रतीकोपासनं चेत् तत् कथं भवेत् इत्युक्ते प्रतीकस्य विस्मरणं न भवेत् प्रतीकस्य विस्मरणम् इत्युक्ते प्रतीकप्रतीतिः न अपगच्छति प्रतीकस्य प्रतीकत्वेन प्रतीतिः न अपगच्छति उत्कृष्टतादात्म्यचिन्तनं च क्रियते एवं यदि वर्तते तर्हि तत् प्रतीकोपासनं प्रतीकस्य दृष्टिः प्रतीकदृष्टिः गता प्रतीकदृष्टिः नाम प्रतीकं स्वेन रूपेण न प्रतीयते यत् तत्र आरोप्यते तदेव प्रतीयते इति मन्यतां तदा सम्पदुपासनम् एवम् इदमेव वैलक्षण्यं सालग्रामे विष्णुचिन्तनं क्रियते चेत् सालग्रामः अत्र आलम्बनं विष्णुः आरोप्यः तादात्म्येन विष्णुः सालग्रामे आरोप्यते सालग्रामः विष्णुरेव इति उपासनकाले इदानीं सालग्रामः सालग्रामत्वेन प्रतीयते विष्णुरपि प्रतीयते तत्र तादात्म्येन विष्णुत्वेन विष्णुरपि प्रतीयते सालग्रामे एव एतत् कथम् इत्युक्ते न क्लेशो नास्ति प्रमाणेन प्रतीयते इति उच्यते खलु आहार्यारोपः तस्मिन् आहार्यारोपस्य बाध्यत्वं बाधकत्वम् इत्यादिकं नास्ति इच्छया जायते सालग्रामं विष्णुत्वेन चिन्तयिष्यामि इति इच्छया चिन्तनम् आरभ्यते उपासनं भवति इदानीम् अत्र सालग्रामत्वं तत् किमुच्यते धर्मितावच्छेदकं न्यायशास्त्रभाषया उच्यते चेत् धर्मितावच्छेदकं सालग्रामत्वं धर्मितावच्छेदकं प्रतीयते नाम सालग्रामः अत्र धर्मी तस्मिन् विष्णुः तादात्म्येन चिन्त्यते तत्र सालग्रामत्वप्रतीतिं संरक्ष्यैव यदा विष्णुतादात्म्यचिन्तनं क्रियते तदानीम् इदं प्रतीकोपासनम् इति व्यवहारः क्रमेण तत्र सालग्रामत्वप्रतीतिरेव नास्ति सा नष्टा इति मन्यतां विष्णुः विष्णुः इत्येव चिन्तनं प्रवर्तते चेत् तत् सम्पदुपासनम् इदमेव वैलक्षण्यम् अपकृष्टे उत्कृष्टतादात्म्य आरोपः इति उभयत्र तुल्यम् इदं लोके इदानीं भवता सालग्रामे विष्णुपासनं यत् क्रियते तत् प्रतीकोपासनं वा सम्पदुपासनं वा इति पृष्टे द्वेधापि भवितुमर्हति स्वेनैव ज्ञातुं शक्यते तत्र नियामकं किमपि नास्ति उभयथापि कर्तुं शक्यते वेदे तु यदा विधानं भवति तत्र प्रतीकोपासनं विधीयते वा सम्पदुपासनं विधीयते वा इत्यत्र तात्पर्यलिङ्गानि भवन्ति तत् सम्पदुपासनं विधीयते इति निर्णयो जातश्चेत् प्रतीके तदुपासनं यदा आरभ्यते आरम्भकाले प्रतीकं प्रतीयते
क्रमेण प्रतीकदृष्टिः परित्यक्तव्या। इदानीं विश्वे देवा एव प्रतीयन्ते मनसि। अनन्तं वै मनः अनन्तो अनन्ता विश्वे देवा इत्युक्ते विश्वे देवा एव यदा प्रतीयन्ते तदा तथैव अपेक्षते। मनो ब्रह्मेत्युपासीत इति तु प्रतीकोपासनस्य विधानम् इति कृत्वा अत्र मनः अत्र प्रतीकं। मनसि ब्रह्मतादात्म्यचिन्तनं क्रियते। मनः ब्रह्मा इति चिन्तनीयमिति। इदानीं मनः मनस्त्वेन उपासनकाले मनसः मनस्त्वेन प्रतीतिरिष्यते। इदमेव वैलक्षण्यम्। इदमपि उच्यते प्रतीकोपासने तु प्रतीकस्यैव उपास्यत्वं। प्रतीकस्य प्राधान्यं वर्तते प्रतीकोपासने। प्रतीकस्यैव उपास्यत्वम्। एवम् आम् प्रतीकस्यैव उपास्यत्वम् उत्कृष्टरूपेण। सम्पदुपासने आरोप्यस्यैव उपास्यत्वम्। अयमपि विशेषः। सालग्रामे तत्र विष्णुदृष्टिः क्रियते इति मन्यतां। पूजायां विष्णोः सालग्रामद्वयं वर्तते चेत् विष्णुः एकः खलु, परन्तु सालग्रामद्वयं वर्तते चेत् सालग्रामद्वयस्यापि तत्र आदरः पृथक् क्रियते। कुतः इत्युक्ते तत्र एतदर्थं मया किमर्थम् उक्तं, प्रतीकस्यैव उपासनं भवति। प्रतीकस्य विष्णुदृष्ट्या उपासनम् इत्येव। नो चेत् तत् प्रतीकोपासनं न। प्रतीकं विस्मृतं चेत् प्रतीकोपासनं न इति। मन आदिषु ब्रह्मदृष्ट्यध्यासः अयमेकः प्रकारः। एतत् किमर्थम् उच्यते, तत्त्वमसि इत्यत्र एतेषु उपासनाप्रकारेषु किमपि उपासनं विधीयते इति भवता वक्तव्यं। तत् वक्तुं न शक्यते इति। तदर्थम् एतेषु प्रकारेषु एकोपि प्रकारः तत्त्वमसि इत्यत्र वाक्यस्य तात्पर्यविषयो न इति वक्तुम् इदं प्रसङ्गादुच्यते। नापि विशिष्टक्रिया योगनिमित्तं वायुर्वावसंवर्गः प्राणोवावसंवर्गः इतिवत् इदं प्रकारान्तरं न वस्तुगत्या। पूर्वोक्तप्रकारापेक्षया किञ्चित् प्रकारान्तरमिति नास्ति अत्रापि, परन्तु भाष्यकारैः किञ्चित् पृथक् उक्तम्। इदं किमस्ति, विशिष्टक्रियायोगनिमित्तम्। अत्रापि समानधर्ममादाय चिन्तनमेव। वायुर्वावसंवर्गः प्राणोवावसंवर्गः संवर्गत्वेन रूपेण किञ्चित् वैलक्षण्यम् अत्र किमित्युक्ते, अन्यदृष्टिः अन्यत्र आरोप्यते इति नास्ति। अन्यदृष्टिः अन्यत्र आरोप्यते इति नास्ति। विद्यमानमेव धर्मं स्वीकृत्य चिन्तनं क्रियते। एवमपि उपासनं भवति। तदर्थम् इदम् उदाहरणं। वायुर्वावसंवर्गः। संवर्गः इत्युक्ते विलयस्थानं संवृज्यते अस्मिन् संवर्गः। वायौ सुषुप्तिकाले नाम प्रलयकाले वायौ सर्वं विलीयते। वायुरपि अन्यत्र विलीयते, तदन्यत्। अस्तु, वायौ स्वकार्याणि सर्वाणि विलीयन्ते किल। एवं सूत्रात्मा वायुः इत्युच्यते। सुषुप्तिकाले अस्माकं सुषुप्तिकाले प्राण एव एकधा भवति इत्यादि श्रुतिरस्ति। प्राणे सर्वं विलीयते इत्यादि श्रुतिरस्ति। एवञ्च अन्यत् सर्वं स्वस्मिन् प्रविलापयति अयं धर्मः वायौ वर्तते। तं विद्यमानमेव धर्मम् आदाय वायोः चिन्तनं कर्तव्यं। वायुः नाम अनेकेषु धर्मेषु विद्यमानेषु इमम् एकं धर्मम् आदाय वायोः चिन्तनं कर्तव्यम्। एवं प्राणस्य चिन्तनं कर्तव्यम्। तत्र वायुशब्देन कस्य ग्रहणं, प्राणशब्देन कस्य? प्राणशब्देन सूत्रात्मनः प्राणशब्देन अन्तः विद्यमानः प्राणः स्वीकर्तुं शक्यते। एवं वायुशब्देन सामान्यः वायुः बाह्यो। सूत्रात्मा इति व्याख्याने तत्र हिरण्यगर्भपर्यन्तं गत्वा व्याख्यातं। तत् वक्तुं शक्यते इति भाति, परन्तु द्रष्टव्यं। तत्र प्रकरणे सूत्रात्मा इति व्याख्यातं वा इति द्रष्टव्यं। छान्दोग्ये अस्ति, तदेकवारं द्रष्टव्यम्। अस्तु, प्रकृते अपेक्षितं तु एतावदेव। इदं किं भवति, विद्यमानमेव धर्मं चिन्तयति। तदपि एकम् अयमपि एकः उपासनप्रकारो भवति। सालग्रामे विष्णुः इति चिन्तने तत्र विद्यमानो विष्णुः तादात्म्येन सालग्रामो न, अतः अविद्यमानस्य तादात्म्येन चिन्तनं।
इदानीं विष्णुः चतुर्भुजः इति चिन्त्यते इति मन्यतां विष्णुः चतुर्भुजः भवेत् तत्र न भवति इति नास्ति किल पुराणे वर्णनमस्ति सा देवता तथा नास्ति इत्यत्र प्रमाणं नास्ति तर्हि पुराणप्रसिद्ध्या विष्णुः चतुर्भुजः इति इदं चिन्तनं विद्यमानस्यैव धर्मस्य चिन्तनं विद्यमानस्य धर्मस्य चिन्तनम् उपासनं न भवति इति न भवति चिन्तनं कर्तुं शक्यते खलु तस्य चरितं पुराणादिभ्यः अवगत्य एतादृशगुणविशिष्टः एतादृशमाहात्म्यविशिष्टस्य विशिष्टः अयम् इति यदा एवम् इति तस्य स्वरूपं वैलक्षण्येन ज्ञात्वा तत्स्वरूपं मनसि एवं चिन्तयति इत्युक्ते तद् उपासनमेव भक्त्या चिन्तनं यद्भवति विद्यमानस्य धर्मस्य अनुसन्धानं तदपि उपासनं भवति तदत्र विधीयते वा तत्त्वमसि वाक्ये जीवब्रह्मणोरैक्यं विद्यमानमेव चिन्त्यते इति मन्यताम् तथापि विद्यमानस्यापि चिन्तनोपदेशो नायम् अभेदभावनया यतितव्यम् इति मुक्तावल्याम् उक्तं खलु तथा न अभेदश्चिन्त्यताम् इति अयम् उपदेशो न अभेदो वर्तते इति उपदेशः चिन्त्यतां चिन्तनीयं वा न वा इति त्वदधीनं तावदेव त्वया न चिन्त्यते चेदपि अभेदः वर्तते एव इति वस्तुस्थितिकथनं तत् इति अस्माकम् अपेक्षते वस्तुस्थितिकथनं न तु चिन्तनोपदेशः कुत्र न किञ्चित् वैलक्षण्यं तदर्थमेव मया उक्तं विद्यमानस्य धर्मस्य चिन्तनम् इत्येतस्य उदाहरणम् उक्तं संवर्गविद्या इति पूर्वं तु अन्यस्य तादात्म्य आरोपः इति आसीत् एतावदेव मनः न विश्वे देवाः विश्वे देवाः अन्ये विश्वे देवा एव चिन्त्यन्ते प्रतीकोपासनं नास्ति किल किल इदं सम्पदुपासनं तत् इयं संवर्गविद्या अपि सम्पदुपासनम् इति वक्तुं शक्यते वा इति अथवा अवान्तरविभागः इत्येव अस्तु भाष्यकारैः पृथक् उक्तं खलु अन्यदृष्टिर्नास्ति इति कृत्वा पृथक् प्रकारः इति चिन्तयितुं शक्यते इति एतानि उपासनानि भवन्ति इतः परम् उपासनमिति व्यवहारो नास्ति चेदपि चिन्तनविशेषः कर्म अनुष्ठानकालेपि चिन्तनविशेषाः दृश्यन्ते यद्यपि तस्य उपासनम् इति व्यवहारो नास्ति उपासनमिति चिरकालं यदा अनुवर्तते मनोवृत्तिः तदा एव उपासनमिति व्यवहारः तदभावे उपासनमिति व्यवहारो नास्ति चेदपि चिन्तनम् इति भवति यथा आज्यावेक्षणादि कर्मवत् कर्माङ्गसंस्काररूपं पत्न्यवेक्षितम् आज्यं भवति इति पत्न्या आज्यावेक्षणम् इति किञ्चित् क्रियते आज्यावेक्षणं नाम एवमेव दर्शनमिति न तद् दर्शनम् इति किञ्चित् अनुष्ठानं वर्तते किञ्चित् द्रष्टव्यम् इति अस्ति तत् बुद्धिपूर्वकं किञ्चित् कार्यं भवति खलु अकस्मात् चक्षुस्सन्निकर्षेण एव तेन अकस्मात् पत्नी तत्रैव अस्ति सा एवम् आज्यं पश्यति तावता आज्यावेक्षणं जातमिति न आज्यावेक्षणम् इति किञ्चित् बुद्धिपूर्वकक्रिया अवेक्षणक्रिया अस्ति मन्त्रोच्चारणपूर्विका आज्यावेक्षणक्रिया वर्तते तर्हि इदमपि एकं चिन्तनरूपं भवति नाम ज्ञानं स्वाभाविकं ज्ञानं न विधातुं शक्यते स्वाभाविकं ज्ञानं न विधेयं विधातुम् अयोग्यं पत्न्या अवेक्षणं कर्तव्यम् अवेक्षणं नाम ज्ञानविशेषः खलु चक्षुरिन्द्रियसन्निकर्षेण जायमानं ज्ञानमेव तत् चक्षुरिन्द्रियसन्निकर्षेण जायमानं ज्ञानमेव तत् इदम् आज्यसंस्कारार्थं विधीयते पत्नी यदा आज्यं पश्यति तदा आज्ये तत्र दर्शनविषयत्वं जायते तेन आज्ये कश्चन अदृष्टसंस्कारो जायते इति तत्र दर्शपूर्णमासयोः एका अङ्गभूता क्रिया वर्तते एतदर्थम् इदानीं पत्नी तु तत्र आज्यं तत्रैव अस्ति पत्नी अकस्मात् आज्यं पश्यत्येव कदाचित् सा पश्यन्ती एव उपविशति इति मन्यतां तदानीमपि आज्यावेक्षणमिति क्रिया पृथक् कर्तव्या एव तत्सन्दर्भे इदानीं
एवं यदा बुद्धिपूर्वकम् अनुष्ठेया भवति तदा तत् ज्ञानमपि तत् केवलं ज्ञानं न स्वाभाविकं ज्ञानं न एवं कर्तव्यम् इति बुद्धिपूर्वकं चक्षुरिन्द्रियप्रसारः कर्तव्यः तेन उत्पद्यमानं ज्ञानं तत् किं भवति चिन्तनरूपमेव भवति चिन्तनं नाम चिन्तनमिति चक्षुसन्निकर्षे विद्यमानेपि इच्छापूर्वकम् उत्पादनीयं तत् अत एव स्वाभाविकं ज्ञानमिति न वक्तुं शक्यते अत एव उपासनमिति व्यवहारो नास्ति चिरस्थायित्वाभावात् सकृद्दर्शनमात्रेण संस्कारः जायते इति कृत्वा उपासनमिति व्यवहारो नास्ति उपास्तिक्रियायां तत्र धात्वर्थ एव तथा वर्तते सकृद्वृत्तिः उत्पन्ना इत्युक्ते उपासनमिति व्यवहारो नास्ति चिरस्थायिनी वृत्तिः अपेक्षते अस्तु नापि आज्यावेक्षणादिकर्मवत् कर्माङ्गसंस्काररूपं कर्माङ्गस्य संस्कारः कर्माङ्गस्य आज्यस्य संस्कारः तद्भवति तद्वदत्र किम् अत्र किम् इत्युक्ते तत्त्वमसि इति चिन्तनेन इत्युक्ते ब्रह्माभेदचिन्तनेन आत्मनि कश्चन संस्कारो भवति तेन अदृष्टरूपः कश्चन संस्कारो भवति इति न एतत् तर्हि एतत् सर्वं न प्रतीयते वाक्यादिति एवं वक्तुं किं आत्मा प्रथमतः अन्यस्य अङ्गमिति वक्तव्यं कर्माङ्गभूत इति खलु वर्तते तद्वत् कर्माङ्गत्वम् आत्मनः वक्तव्यं कर्माङ्गत्वं तु वक्तुं न शक्यते तत्र कर्तृत्वादि शून्यत्वेन उपदिश्यमानत्वात् आत्मनः कर्माङ्गत्वं वक्तुं न शक्यते तर्हि अन्याङ्गत्वं वक्तव्यं किमङ्गत्वम् उच्यते मोक्षाङ्गत्वं वा एतत् सर्वम् अनुपपन्नं तस्मात् अङ्गत्वेन प्रथमतः आत्मनः ग्राहकं प्रमाणं नास्ति इति कृत्वा कर्माङ्गसंस्कारः अत्र विधीयते इत्यपि असङ्गतम् इति सम्पदादिरूपे हि इदानीं भाष्यकाराः एव वदिष्यन्ति सम्पदादिरूपे हि ब्रह्मात्मैकत्वविज्ञाने अभ्युपगम्यमाने को दोषः तथैव उच्यताम् एतेषु प्रकारेषु यत्किञ्चित् उपासनम् अत्र विधीयते इति उच्यताम् इत्युक्ते न शक्यते तत्त्वमसि अहं ब्रह्मास्मि अयमात्मा ब्रह्म इत्येवमादीनां वाक्यानां ब्रह्मात्मैकत्ववस्तुप्रतिपादनपरः पदसमन्वयः पीड्येत पदसमन्वयः नाम पदानां पदतात्पर्यं तात्पर्यविषयीभूतः अन्वयः तात्पर्यानुकूलः अन्वयः न केवलं पदान्वयः वाक्यान्वयः प्रकरणान्वयः एतत् सर्वं षड्विधैस्तात्पर्यलिङ्गैः अस्माभिः निश्चीयमानः यः अन्वयः सः नष्टः स्यात् एतत् सर्वं तत्र नोच्यते इति तत्रैव परीक्षणीयम् उपनिषत् ग्रन्थमादाय एव द्रष्टव्यम् तत् सूचयित्वा एतत् सर्वम् अत्र उपासनं न विवक्षितं तत्रैव छान्दोग्ये अन्ते भाष्यकारैरेव इदं वर्णितम् इदम् उपासनं विधीयते इति स्वीक्रियताम् इत्युक्त्वा अनेके अन्ते विचारस्य उपसंहारकाले तत्त्वमसि वाक्यार्थस्य निरूपणस्य अन्ते भाष्ये वर्तते अत्र उपासनं न विधीयते तत्रैव द्रष्टव्यम् भिद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः इति च एवमादीनि अविद्यानिवृत्तिफलश्रवणानि उपरुध्येरन् तदपि भिद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः इति एतस्मिन् ज्ञाते ज्ञानमात्रेण भिद्यते हृदयग्रन्थिः हृदयग्रन्थिः इत्युक्ते अन्तःकरणं छिद्यन्ते सर्वसंशयाः इत्येवम् एवमादीनि हृदयग्रन्थिश्छिद्यते सर्वसंशयाः छिद्यन्ते इत्युक्ते तस्य मूलकारणम् अविद्या नश्यति इत्यर्थः तर्हि अविद्यानाशकं किञ्चित् अत्र उपदिश्यते ज्ञानमेव वस्तुस्वरूपं बोधयितुमेव इदं वाक्यं प्रवृत्तं यतः वस्तुस्वरूपबोधेन खलु अविद्या निवर्तते न तु एवं तदेव तस्मिन् दृष्टे परावरे इति
दर्शनमात्रेण अविद्या निवर्तते इति वर्तते, अत एव उपासनं न विधीयते। ब्रह्मवेद ब्रह्मैव भवति इति च एवमादीनि तद्भावापत्तिवचनानि सम्पदादिपक्षे न सामञ्जस्येन उपपद्येरन्। अत्यन्त ऐक्यं फलम् उच्यते। अत्यन्त ऐक्यम् उपासनस्य फलम् इति कुत्रापि न भवति। उपासनफलं ब्रह्मवेद ब्रह्मैव भवति इति तद्भावापत्तिवचनम्। अत्र यदि उपासनं विधीयते तर्हि उपासनेन उपास्य देवतया ऐक्यं भवति इति वर्तते। तदेव ऐक्यं तत् मुख्यम् ऐक्यं न इति। उपास्य देवतया सह उपासकस्य यद् ऐक्यम् उपासनफलत्वेन श्रूयते तन्न मुख्यम् ऐक्यम्। अत एव सामञ्जस्येन नोपपद्येरन् इति कथञ्चित् उपपद्येरन्। कथञ्चित् उपपादयितुं शक्यते। तत्र सालोक्यं सारूप्यं सामीप्यं सायुज्यम् इति नास्ति, सायुज्यं तद्भवति। सायुज्यमपि भवति। सायुज्यं नाम न मुख्यम् ऐक्यं। सायुज्यं नाम मुख्यम् ऐक्यं नास्ति। तदपि अदृष्टपरिसमाप्तिपर्यन्तमेव कर्मफलं किल। प्रकृतिलयः इति न, प्रकृतिलयः अन्यः प्रकारः। प्रकृतिलयः इति एकः अस्ति, तदन्यः प्रकारः। इदम् उपास्य देवतया सह ऐक्यम्। इदम् एवञ्च ब्रह्म इति किञ्चित् उपास्य देवता तया सह ऐक्यं भवति इति उच्यते। तदुपासनफलं भवतु इत्युक्ते उपासनफलत्वेन उच्यमानम् ऐक्यं मुख्यम् ऐक्यं न भवति। अत्र उच्यमानम् ऐक्यं मुख्यमेव ऐक्यम् इत्यत्र तात्पर्यग्राहकं वर्तते। तदपि मुख्यम् ऐक्यं नास्ति। प्रकृतिर्नाम अचेतना। अचेतनपदार्थे चेतनस्य कथं मुख्यम् ऐक्यं न भवति। तस्मात् न सम्पदादिरूपं ब्रह्मैकत्वविज्ञानम्। अत्र ये अत्र आन्लैन् द्वारा शृण्वन्ति म्यूट् कुर्वन्तु, ततः शब्दः अत्र आगच्छति। यदा प्रष्टव्यं तदा प्रष्टुं शक्यते। तस्मात् न सम्पदादिरूपं ब्रह्मात्मैकत्वविज्ञानम् अतो न पुरुषव्यापारतन्त्रा ब्रह्मविद्या किं तर्हि प्रत्यक्षादिप्रमाणविषय वस्तुज्ञानवत् वस्तुतन्त्र। अवगतं किल। सम्पदादिरूपत्वं वक्तुं न शक्यते। उपासनविशेषः विधीयते इति नैव वक्तव्यम्। अतः पुरुषव्यापारतन्त्रा ब्रह्मविद्या न भवति इत्युक्ते इच्छाप्रयत्नसाध्या नास्ति। ज्ञानम् इच्छाप्रयत्नसाध्यं नास्ति। तत् प्रमाणव्यापारेण स्वयमेव जायते। इयं वृत्तिश्चेत् उपासनात्मिका वृत्तिस्तु बुद्धिपूर्वकं प्रयत्नेन निष्पाद्यमाना भवति इति अनयोर्वैलक्षण्यमस्ति। तस्मात् पुरुषव्यापारतन्त्रा ब्रह्मविद्या नास्ति। किं तर्हि प्रत्यक्षादिप्रमाणविषय वस्तुज्ञानवत् वस्तुतन्त्र। प्रत्यक्षादिप्रमाणेन यदा वस्तुज्ञानं भवति तत्र पुरुषस्य स्वातन्त्र्यं नास्ति। सामग्रीसम्पादने एव स्वातन्त्र्यं। सामग्र्यां सम्पन्नायां तत्र प्रत्यक्षज्ञानं स्वयमेव भवति। मया पुस्तकं द्रष्टव्यम् इति कृत्वा चक्षुः उद्घाट्यते। इदानीं पुस्तकमेव मया द्रष्टव्यमस्ति, परितो विद्यमानं न द्रष्टव्यमिति कर्तुं शक्यते वा? न शक्यते। तत् कर्तव्यं चेत् इच्छया विशिष्य इच्छाविशेषेण न इच्छाविशेषेण वस्तुन्तरेभ्यः च वस्तुन्तरस्य प्रतीतिर् यथा न स्यात् तत्र प्रबलायाः इच्छायाः प्रतिबन्धकत्वम् उच्यते। अन्यविषयक इच्छा अन्यविषयकप्रतीतिप्रतिबन्धिका इति किञ्चिदस्ति। तादृशप्रबल इच्छाविशेषेण किञ्चित् एकाग्रीकरणं कृत्वा कथञ्चित् शक्यते। एतत् सर्वं प्रमाणव्यापारो न बुद्धिं मर्दयन् दृष्टः घटतत्त्वस्य वेदिता। विद्यारण्य श्लोकः अस्ति।
घटतत्त्वस्य वेदिता बुद्धिं न मर्दयन् दृष्टः बुद्धेः तत्र मर्दनं नाम स्वेच्छया वशीकरणम् इति नापेक्षते घटं पश्य द्रष्टुमिच्छसि वा चक्षुः उद्घाट्यतां तावदेव घटदर्शनं भवति अनिच्छतोपि भवति भवता इच्छया नियमयितुं न शक्यते इच्छा नास्ति चेदपि तत् दर्शनं भवत्येव अनिच्छतोपि दूरात् दुर्गन्धज्ञानदर्शनात् इति विवरणवाक्यम् अनिच्छतोपि दूरात् दुर्गन्धज्ञानं मम मास्तु दुर्गन्धप्रतीतिर् मास्तु इति इच्छा भवति परन्तु नेत्रे घ्राणेन्द्रिय सन्निकर्षे जाते भवत्येव इति कृत्वा प्रमाणाधीनं ज्ञानम् अस्माकं स्वातन्त्र्यं कुत्र इत्युक्ते प्रमाणस्य व्यापारः प्रमेयं प्रति प्रमाणस्य व्यापारः कर्तव्यो न वा तत्र इच्छानुसारेण चक्षुषः उद्घाटनमेव न क्रियते एतत् कर्तुं शक्यते मनस्तु कुत्र अस्ति तत्रापि उपेक्षात्मकं ज्ञानं जायते एव मार्गे गच्छतां तत्र पार्श्वे विद्यमान आपणादिकं दृश्यते तत् स्मरणेन भवति उपेक्षा अनात्मकं ज्ञानं स्मरणस्य कारणम् इति अस्ति मुक्तावल्याम् उपेक्षात्मकं ज्ञानं जायते तत्रापि जायते एव किमपि जायते एव तदस्माकं नियन्त्रणाधीनं नास्ति तत्सर्वम् उपेक्षात्मकं ज्ञानम् अनुव्यवसायो न जायते बहुत्र तस्मात् ज्ञातम् इति तथा इदं न भवति संस्कारोपि न तिष्ठति तस्मात् स्मरणं न जायते इति स्यात् सामग्री नास्ति चेत् त्यज्यतां सामग्री अस्ति चेत् ज्ञानं भवति तावदेव उत्तमया तर्हि मन एव मनः तत्र इन्द्रियान्तरेण सम्बद्धं चेत् कदाचित् न भवत्येव तर्हि सामग्री नास्ति इत्यर्थः सामग्री नास्ति चेत् न जायते अस्ति चेत् जायते एव एवञ्च अन्ततो गत्वा सामग्र्यधीनं ज्ञानं तत्र सामग्र्यधीनं ज्ञानमिति को विशेषः इति प्रष्टव्यं सर्वमपि कार्यं सामग्र्यधीनमेव सामग्र्यां सत्यां जायते एव पुनः को विशेषः इदानीं मया किं वर्णितम् इति भवद्भिः प्रष्टव्यं यतः सामग्र्यां सत्याम् अवश्यं कार्यं जायते इति तु ज्ञानस्य विषये विशेषो न सर्वस्यापि तथैव घटोपि तथैव इत्युक्ते सामग्र्यामेव इच्छाप्रयत्नयोः प्रवेशो वर्तते घटादीनाम् उत्पत्तौ अत्र नास्ति अयं विषयः अग्रे स्पष्टीभविष्यति घटस्य सामग्र्यां कुलालः प्रविष्टः खलु कुलालः किं कुलालत्वेन प्रविष्टो नाम मनुष्यत्वेन प्रविष्टो वा पुरुषत्वेन प्रविष्टो वा न कुलालत्वेन न तत्र उपादानगोचर अपरोक्ष चिकीर्षा कृतिमत्वेन प्रविष्टः कर्तृत्वेन प्रविष्टः कर्ता नाम तत्र चिकीर्षा कृतिमान् चिकीर्षा कृतिमत्वेन प्रविष्टः सः सामग्र्यां न तु स्वरूपेण चिकीर्षा कृत्यादिकं विना कश्चित् पुरुषस्तत्र तिष्ठति चेत् प्रयोजनं सः घटकर्ता वा तर्हि चिकीर्षा कृतिमत्वेन रूपेण कश्चित् प्रविष्टः खलु तद्वारा घटसामग्र्यां चिकीर्षा कृत्योः प्रवेशो वर्तते जातं ज्ञानस्य कर्ता इति कः उच्यते ज्ञानस्य कर्ता इति कः उच्यते ज्ञानस्य कर्ता इति व्यवहर्तुं शक्यते जानादिक्रियायाः कर्ता चैत्रो जानाति ज्ञानाश्रयः न तु ज्ञानानुकूलचिकीर्षा कृतिमान् ज्ञानकर्ता नाम ज्ञानाश्रयः अत एव चैत्रो जानाति इत्यादौ आख्यातस्य आश्रयत्वमर्थः इति वर्णयन्ति एते नैयायिकाः कर्ता अर्थश्चेदपि कर्ता एतादृश एव आख्यातस्य कर्ता अर्थः इति पक्षेपि कर्ता एतादृशः आश्रयत्वमात्रेण कर्तृत्वव्यवहारः तत्र धात्वर्थाश्रयत्वं पर्याप्तम् इदमेव सर्वत्र अस्तु इति अन्ये वदन्ति एवञ्च सर्वथापि
चिकीर्षाकृतिमत्वं कर्तृत्वम् इति ये वदन्ति तैरपि अत्र तत् वक्तुं न शक्यते। अतएव आख्यातार्थः लाक्षणिकः स्वीकृतः। जानाति यतते इत्यादौ नैयायिकैः। एवञ्च इदं वैलक्षण्यं ज्ञान इच्छा आदीनां केषाञ्चित् सामग्र्यां कर्ता चिकीर्षाकृत्यादिमत्वेन न प्रविशति। एवञ्च चिकीर्षाकृत्यादिसामग्र्याघटितसामग्रीजन्यत्वं ज्ञाने विशेषः। इदमेव तत्र पुरुषतन्त्रत्वाभावः इत्यनेन उच्यते। ज्ञानं पुरुषतन्त्रं न, ज्ञानं पुरुषतन्त्रं न, इच्छापि न, इच्छापि न, कृतिरपि न, तदग्रे किञ्चित् भवति। एवञ्च इदमपि न, रागद्वेषादिकमपि न, पुरुषतन्त्रं न। एवमेव एवञ्च एतत् सर्वं वस्तुतन्त्रम् इत्युच्यते। वस्तु दृश्यते, अनुकूलत्वेन प्रतीयते, रागो जायते, रागाश्रयः अहं तावदेव। वस्तुसौन्दर्यमात्रेण तत्र कस्यचित् इच्छा जायते, कस्यचित् न जायते, एतावदेव। एवञ्च ज्ञानं पुरुषव्यापारतन्त्रं न इत्युक्ते पुरुष चिकीर्षादिजन्यं न इत्यर्थः। कृतिरपि अपेक्षते। अत एव मया सामग्र्यां केवलम् इच्छा न प्रवेशिता। तेन किं पृच्छ्यते, इच्छया कृतिर्जायते इति। मया इच्छया कृत्या च यज्जायते तत्रैव पुरुषतन्त्रत्वव्यवहारः। कृतिः कृत्या जायते वा? पर्याप्तं, तावदेव। इच्छया कृत्या च यज्जायते तत्र पुरुषाधीनत्वव्यवहारः। तत् पुरुषाधीनम् इति व्यवहारः, अन्यत्र नास्ति। किमर्थम् उक्तम्? अतो न पुरुषव्यापारतन्त्रा ब्रह्मविद्या। यदि ब्रह्मविद्या उपासनात्मिका स्यात् तर्हि पुरुषव्यापाराधीना स्यात्, अभविष्यत्। न तु एवमस्ति। किं तर्हि प्रत्यक्षादिप्रमाणविषयवस्तुज्ञानवत् वस्तुतन्त्रा एवं भूतस्य ब्रह्मणः तज्ज्ञानस्य च न कयाचित् युक्त्या शक्यः कार्यानुप्रवेशः कल्पयितुम्। तत्र पूर्वपक्षिणा यत् पृष्टं, ब्रह्मोपदेशः कार्यविधिप्रयुक्तः, कार्यान्वयः अपेक्षते। अत्रापि उपासनमेव विधीयते इति कार्यविधिप्रवेशः कर्तव्यः। लिङ्गध्याहारं कृत्वा तत्त्वमसि इत्यादिष्वपि लिङ्गध्याहारं कृत्वा योजनं कर्तव्यमिति प्राभाकरमतरीत्या यत् पृष्टं तदसङ्गतम्। न च विधिक्रियाकर्मत्वेन कार्यानुप्रवेशो ब्रह्मणः। पुनः पृच्छति, अन्यक्रिया मास्तु भोः, विधिक्रिया वर्तते खलु, वेदनक्रिया। वेदनमपि अन्यक्रियावत् नास्ति, तथापि धात्वर्थत्वात् क्रिया इति व्यवहारो वर्तते। यद्यपि प्रयत्नसाध्यं नास्ति वेदनं, स्पन्दात्मकं नास्ति पाकादिक्रियावत्, तथापि वेदनं क्रिया इति धात्वर्थत्वेन क्रिया इति व्यवहारो वर्तते। तास्यां क्रियायाम् अन्वयो भवति किल ब्रह्मणः उपास्तिक्रियायाम् अन्वयो नास्ति चेदपि वेदनक्रियायाम् अन्वयो भवति किल कर्मत्वेन। ब्रह्मकर्मकमिदं वेदनम् इति कृत्वा विधिक्रियाकर्मत्वम् अस्ति। तस्मात् कार्यानुप्रवेशो भवति कथञ्चित् इति न तत्र खण्डनम् उच्यते। अन्यदेव तद्विदितादधो अथो अविदितादधि इति विधिक्रियाकर्मत्वप्रतिषेधात्। विधिक्रियायाः अपि ब्रह्म कर्म न भवति, मुख्यं कर्म न भवति इत्यर्थः। कथञ्चित् वृत्तिविषयत्वं वर्तते, तथापि वेदनं नाम न केवला वृत्तिः, किन्तु वृत्तिप्रतिबिम्बितचैतन्यमिति वक्तव्यं। तद्विषयत्वं नास्ति ब्रह्मणः, चैतन्यविषयत्वं नास्ति, वृत्तिविषयत्वे सत्यपि। तस्मात् विधिक्रियाकर्मत्वप्रतिषेधः कृतः श्रुत्या अन्यदेव विदितादन्यदेव इत्युक्तं। वेदनस्य विषयो न इत्येव वाच्यार्थः।
वेदनविषयत्वं नास्ति इत्यस्य अर्थः कः इति अस्माभिरेव आलोचनीयं। द्वेधा वक्तुं शक्यते, एकं तु चैतन्यविषयत्वं नास्ति इति कृत्वा, अपरञ्च वेदनक्रियां प्रति कर्मत्वं नास्ति, विषयत्वं वर्तते, कर्मत्वं नास्ति। कोऽर्थः ज्ञायते वा? विषयत्वं वर्तते चेत् कर्मत्वं भवति वा? कर्मत्वं सविषयकधातुसमभिव्याहारे कर्मत्वं विषयत्वरूपम् इति लिखन्ति, तथा नियमो नास्ति। कर्मत्वं सत्यं कर्मत्वं विषयत्वरूपं भवति, परन्तु विषयत्वं सर्वं कर्मत्वरूपं न भवति। कर्मत्वं नाम कर्मकारकत्वं विवक्षितं। विषयस्य ज्ञाने अन्वयः नाम ज्ञाधात्वर्थे अन्वयः विषयस्य कर्मकारकम् इति रीत्या अन्वयः कर्तव्यश्चेत् कदा तत् कर्तुं शक्यते? ज्ञानं प्रति जनकत्वं यत्र तदा एव, अन्यथा न शक्यते। पश्यन्तु, परोक्षज्ञानस्यापि पर्वतो वह्निमान्, परोक्षज्ञानस्य वह्निर्विषयः वक्तुं शक्यते, परन्तु कर्म इति न वक्तव्यं। जनकत्वघटितं कर्मत्वं, कर्मकारकत्वं, क्रियाजनकत्वं, क्रियाजनकत्वं वक्तव्यं। क्रियाजनकत्वाभावे कारकत्वव्यवहारो नास्ति। परोक्षज्ञानं विषयजन्यम् इति स्वीकर्तुं शक्यते वा? न शक्यते। विषयं विनापि परोक्षज्ञानं जायते। विषयं विना जायते इत्युक्ते ज्ञानं विषयनिरूप्यं न इति न, ज्ञानस्य कश्चित् विषयः अपेक्षते। ज्ञानं विषयनिरूप्यम् इति उच्यते। ज्ञानं विषयनिरूप्यम् इत्युक्ते विषयं विना ज्ञानम् अवगन्तुं न शक्यते इत्यर्थः। विषयाविषयकज्ञानाविषयत्वं ज्ञानस्य विषयनिरूप्यत्वम् एवम् उच्यते। विषयं कश्चित् विषयः नियमेन अपेक्षते, सामान्यभाषया उच्यते चेत् ज्ञानस्य कश्चन विषयः नियमेन अपेक्षते, सम्यगेव। परन्तु विषयजन्यम् इति नियमः अस्ति वा? विषयजन्यत्वं ज्ञानस्य नियमेन अस्ति वा? प्रत्यक्षज्ञाने वर्तते। तदेव तदेव विषयजन्यत्वं नास्ति। अतीतकालीनघटज्ञानं यदा जायते तत्र घटेन भवितव्यं वा? ज्ञानाव्यवहितपूर्वक्षणे न, तदेव। तर्हि कारणत्वं गतम्। एवञ्च ब्रह्मज्ञानम् इत्यत्र कर्मकारकविधया तस्य क्रियान्वयो नास्ति इति। तद्विषये अग्रे आगमिष्यति, पुनः निरूपयिष्यामि। ग्रन्थे एव भवति न च। एवं वृत्तिविषयत्वसत्त्वेपि कारकविधया कर्मकारकविधया तस्य अनुप्रवेशो मास्तु इति विधिक्रियां प्रत्यपि। अन्यदेव तद् विदितादथो अविदितादधि इति विधिक्रियाकर्मत्वप्रतिषेधात् येनेदं सर्वं विजानाति तं केन विजानीयादिति च। येन इदं सर्वं विजानाति, येन विजानाति, येन इति करणे तृतीया भवतु, येन। अन्यथा विजानाति इति छान्दसम् इति वक्तव्यं स्यात्। येन इति येन इदं सर्वं विजानाति। येन चैतन्येन पुरुषः इदं सर्वं विजानाति इति योजयितुं शक्यते। तदा येन इति करणे तृतीया। येन चैतन्येन पुरुषः इदं सर्वं विजानाति। पुरुषः चैतन्यम् एकमेव खलु इत्युक्ते औपाधिकभेदं प्रकल्प्य अयं व्यवहारः योजनीयः। अहं चैतन्येन दृष्टवान्, अहम् इत्युक्ते कश्चन विशिष्टचैतन्यमिति स्वीकृत्य, चैतन्यमिति साक्षिचैतन्यमिति स्वीकृत्य औपाधिकं भेदं प्रकल्प्य एवं व्यवहर्तुं शक्यते। येन इदं सर्वं विजानाति तं केन विजानीयात् इति च। तथा उपास्तिक्रियाकर्मत्वप्रतिषेधोऽपि भवति। यद्वाचानभ्युदितं येन वागभ्युद्यते
तदेव ब्रह्मत्वं विद्धि नेदं यदिदम् उपासते उपास्तिक्रियाकर्मत्वं ब्रह्मणः श्रुत्या प्रतिषिध्यते विधिक्रियाकर्मत्वं प्रतिषिध्यते सर्वं प्रतिषिद्धमस्ति यद्वाचानभ्युदितं येन वागभ्युद्यते तदेव ब्रह्मत्वं विद्धि नेदं यदिदम् उपासते इति केनोपनिषदि इत्याविषयत्वं ब्रह्मणः उपन्यस्य तदेव ब्रह्मत्वं विद्धि नेदं यदिदम् उपासते त्वं विद्धि इत्युक्तं न उपासते उपास्तिक्रियाकर्मत्वं नास्ति इति अविषयत् एतावता किं जातम् इत्युक्ते उपास्तिक्रियायाः अपि मुख्यं विषयत्वं नास्ति ज्ञानक्रियायाः अपि मुख्यं विषयत्वं नास्ति कर्मत्वं नास्ति इत्युक्त्वा किं क्रियान्वयः कथञ्चिदपि क्रियान्वयः विध्यन्वयो मास्तु तथापि क्रियान्वयो भवति किल कर्मत्वेन विधिक्रियायां वा उपास्तिक्रियायां वा कर्मत्वेन अन्वयो भवति किल इति पृष्ट्वा तदपि नास्ति इति समर्थितम् अत्र समापयामः इतः परं किं भवति इत्युक्ते यदि विधिक्रियाकर्मत्वम् अपि नास्ति तर्हि शास्त्रयोनित्वम् अनुपपन्नम् इति प्रसिद्धः प्रश्नः शास्त्रं व्यर्थं स्यात् शास्त्रयोनित्वम् अनुपपन्नं नाम शास्त्रैकबोध्यत्वम् इति वक्तव्यं किल बोधस्य विषयो न भवति तत् बोध्यम् इति कथम् उच्यते शास्त्रेण बोध्यं नाम शास्त्रजन्यबोधस्य विषयः इति किल अर्थः यः ज्ञानस्यैव विषयो न भवति तत् शास्त्रेण बोध्यम् इति कथं वक्तुं शक्यते तस्मात् शास्त्रं व्यर्थं स्यात् इति प्रसिद्धः अयं प्रश्नः अत्रापि उत्थापनीयः खलु इदानीम् अस्य सन्दर्भः आगतः अतः तद् उत्थाप्य परिह्रियते अग्रे ॐ शम्मरुणः